अथ गरुडकवचम्। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति
त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः। श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः। सूर्यतालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महतेजः कटिं मे पातु वायुनः। उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघनं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति। त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः। श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः। सूर्यतालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महतेजः कटिं मे पातु वायुनः। उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघनं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति। त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारदभगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः। श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुराहतः। नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः। सूर्यतालु च कण्ठे च भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महतेजः कटिं मे पातु वायुनः। उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा। पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा।
इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेयप्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पार्हि वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिर्ः गुल्फौ विष्णुरथः सदा
पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। अस्य श्रीगरुडकवचस्तोत्रमन्त्रस्य नारद भगवान् ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। ॐ शिरो मे गरुडः पातु ललाटे विनीतासुतः नेत्रे तु सर्पः पातु कर्णः पातु सुराहतः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यतालु च कण्ठे च भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं मे पातु वायुनः उरु मे पातु उर्गिरिः गुल्फौ विष्णुरथः सदा पादौ मे तक्षकः सिद्धः पातु पादाङ्गुलिस्तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा इत्येवं कवचं दिव्यं पापघनं सर्वकामदं यः पठेत प्रातरुत्थाय विषदोषं न पश्यति त्रिसन्ध्यं पठते नित्यं बन्धनात् मुच्यते नरः द्वादशाहं पठेदस्तु मुच्यते सर्वकिल्बिषः। इति श्री नारद गरुड संवादे गरुड़ कवचं सम्पूर्णम्।